वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य लघुशब्देन्दुशेखरे शब्दाधिकारे अजन्तभागे अल्लोपोनः इत्यारभ्य संख्याविसायपर्यन्तं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः अल्लोपोनः अंगावयव असर्वनामस्थान यजादि स्वादि परः यः अन् तस्य अकारस्य लोपः स्यात् तत्र तप्रकरणस्य किं प्रयोजनम् इति विचारः। द्वितीयः अंशः अचः परस्मिन् पूर्वविधौ इत्यत्र यथा पूर्वस्य विधिः पूर्वविधिः तद्वत् पूर्वस्मात् परस्य विधिः पूर्वविधिः इति पंचमी समासोऽपि आश्रीयते इति अंशस्य विचारः। तृतीयः अंशः पंचमी समासस्य अनित्यत्वम् इति। चतुर्थः अंशः पूर्वत्रासिद्धेन स्थानिवत् पूर्वत्रासिद्धीये कार्ये कर्तव्ये स्थानिवत्वं न भवति इति। पंचमः अंशः पद्दन्नोमास् इति सूत्रे प्रभृतिग्रहणं प्रकारार्थं प्रकारः सादृश्यं सादृश्यं च सुत्वेन इति एवं रीत्या विचारः प्रवर्तते। अन्तिमः अंशः संख्याविसाय इत्यादि सूत्रस्य व्याख्यानं तत्र द्व्यन्नः प्रियः एतदेव प्रयोजनम् इति प्राचीनैः उक्तं तद्विषये विचारः। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः अल्लोपोनः अल्लोपः अनः अत् इति तपरकरणं कृतं। तपरकरणस्य किं प्रयोजनम् इति विचारः। ततः रसाभ्यां नोणः समानपदे रसाभ्यां नः णः भवति इति। योष्णः अत्र पूर्वस्मात् परस्य विधौ इति पंचमी समास पक्षः विचार्यते। पंचमी समास आश्रयणे किं प्रमाणम् इति विचारोऽपि प्रवर्तते। मूले कौमुद्यां तु इति शब्दः प्रयुक्तः। तु शब्द प्रयोगेण पंचमी समासस्य अनित्यत्वं सूचितम्। वस्तुतस्तु पूर्वविधौ इत्यत्र पंचमी समासस्य अनित्यत्वाश्रयणे मानं नास्ति इति ग्रन्थकृतः यः आशयः वर्तते तस्य प्रतिपादनम्। पद्दन्नोमास् इति सूत्रं पूर्वं व्याख्यातं। तत्र षष् प्रभृतिषु इति प्रभृतिग्रहणं प्रकारार्थं। प्रकारः नाम सादृश्यं। केन धर्मेण सादृश्यम् इति विचारः। पद्दन्नोमास् इति सूत्रे पदादयः आदेशाः आदेशैः स्वानुरूपाः स्थानिनः आक्षिप्यन्ते इति पूर्वमुक्तम्। वस्तुतस्तु पदादयः आदेशाः न किन्तु पदादीनि प्रकृत्यन्तराणि इति प्रतिपादनम्। पर्यायपदेषु एकशेषः अस्ति वा न वा इति विचारः। ततः संख्याविसाय इति सूत्रस्य व्याख्यानं द्व्यन्नः प्रियः इति एतस्य उदाहरणम् इत्यस्य विचारः। अल्लोपोनः अत् अल्लोपः अनः इति एकः विभागः इति केचन अभिप्रयन्ति। परन्तु शेखरकारः अत् लोपः अनः इति त्रिपदात्मकं सूत्रम् इति अभिप्रैति। अत् लुप्तषष्ठीकं पदम् अतः इत्यर्थः। अनः इत्यपि षष्ठ्यन्तं पदम् अवयव षष्ठी। अतः इति
यत् षष्ठ्यन्तं पदं वर्तते तस्य अनः इति विशेषणं भवति, अर्थात् विशेषणत्वेन अन्वेति। अनः अवयवः यः अत् नाम अकारः, ह्रस्वः अकारः। अंगस्य इति पदम् अधिक्रियते अंगाधिकारस्थत्वात्। अंगस्य इत्यपि अवयव षष्ठी। केन अन्वेति? अंगावयवः इति अनः इत्यनेन अन्वेति। भस्य इति अधिक्रियते। एवञ्च अंगावयव असर्वनामस्थान यजादिस्वादि परः यः अन् तस्य अकारस्य लोपः भवति इति सूत्रार्थः फलति। अत्र सूत्रे अत् इति तपरकरणं कृतं। तपरकरणस्य किं प्रयोजनम् इति प्रश्नः जायते। तस्य समाधानमुच्यते आन इति। आन कथं प्रयोजनम्? अनधातुः। अनधातोः क्विप् प्रत्ययः। क्विप् प्रत्यये अनुनासिकस्य क्विझलोः ङीति दीर्घः। दीर्घे आन् इति शब्दः। तस्य द्वितीय बहुवचने अत्र द्वितीय बहुवचनं किल आन्, तत्र स्थानिवद्भावेन अन्त्वं वर्तते। यदा स्थानिवद्भावेन अन्त्वम् आन् अनुनासिकस्य क्विजलोः किङिति तत्र दीर्घः कृतः आन्, कस्य स्थाने? अन्। आनुमानिक स्थानिवद्भावेन अन् इत्यस्य स्थाने आन् इति आदेशः। एवञ्च स्थानिवद्भावेन अन्त्वात् प्रकृते शस् यतिभं यादिषु अजादिषु कप्रत्ययावदिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं भसंज्ञं भवति। भसंज्ञा वर्तते। असर्वनामस्थान अजादि प्रत्ययः परत्वेन वर्तते। अतः स्थानिवद्भावेन अन्त्वात् भसंज्ञायाः सत्वेन अत्र लोपापत्तिः अल्लोपोनः इति सूत्रेण अकारस्य लोपः प्रसज्येत। तद्वारणाय किं वक्तव्यं? तपरकरणं कर्तव्यं। ह्रस्वस्य अकारस्यैव लोपः इति। योष्णः योषन् शब्दः अल्लोपोनः, तस्य उदाहरणं दीयते। योषन्। ततः द्वितीय बहुवचनं शस् प्रत्ययः भसंज्ञा वर्तते। अल्लोपोनः अंगावयव असर्वनामस्थान सर्वं परत्वेन वर्तते। अतः अनः अकारस्य लोपः। यदा लोपः कृतः योष् न अस् शकारात् नकारः परत्वेन वर्तते। रसाभ्यां नोनः समानपदे तेन सूत्रेण नकारस्य णत्वं योष्णः इति रूपं सिद्ध्यति। अत्र विचारः क्रियते अचः परस्मिन् पूर्वविधौ। पूर्वविधौ इत्यत्र द्विधा समासः वक्तुं शक्यते। पूर्वस्य विधिः पूर्वविधिः, पूर्वस्मात् विधिः पूर्वविधिः। प्रकृते पूर्वस्य विधिः इत्युक्तौ स्थानिवत्वस्य प्रसक्तिः नास्ति। कुतः? पूर्वस्य कार्यं किमपि नास्ति। परन्तु पंचमी समास पक्षे कथम् अर्थः वर्तते? पूर्वस्मात् परस्य विधौ कर्तव्ये आदेशः स्थानिवद् भवति। अचः परस्मिन् पूर्वविधौ। प्रकृते योष् न अस् पूर्वः शकारः भवति। पूर्वस्मात् परः नकारः। तस्य णत्वरूपे कार्ये कर्तव्ये
अल्लोपस्य स्थानिवत्वम् अल्लोपो नः अकारस्य लोपः जातः तस्य यदि स्थानिवत्वं तर्हि तत्र रसाभ्यान्नोनः समानपदे इति न प्रवर्तते इति तत्र विचारः भवति। अत्र अचः परस्मिन् कथं पूर्वस्मात् परस्य पूर्वस्य विधिः कथं अर्थद्वयं लभ्यते इति प्रश्नः जायते। अचः परस्मिन् इति सूत्रे पूर्वविधौ इति अस्ति किल तस्य आवृत्तिः क्रियते। एकस्य पूर्वस्य विधिः पूर्वविधिः एवं तत्र षष्ठी तत्पुरुषः अन्यस्य पंचमी तत्पुरुषः पूर्वस्मात् विधिः पूर्वविधिः को वार्थः पूर्वस्मात् परस्य विधौ कर्तव्ये अजादेशः स्थानिवद् भवति इति। अस्य नाम पंचमी तत्पुरुष स्वीकारस्य प्रयोजनं किं भवति प्रत्ययिशन् इत्यादिकं सिद्ध्यति। तत्र जुस्वारणं नो चेत् तत्र सिजभ्यस्त विधिभ्यश्च झेः जुस् प्रसज्येत। जुस्वारणं पंचमी तत्पुरुषस्य पंचमी समासाश्रयणस्य प्रयोजनं भवितुम् अर्हति। कथं प्रत्ययिशन् पश्यामः रूपं प्रतिपूर्वकः इण् धातुः प्रत्येतुमिच्छति प्रत्येतुम् इच्छति प्रतिपूर्वकः इण् धातुः सन् प्रत्ययः सन् प्रत्यये सनि च ततः पूर्वतनं सूत्रं नौ गमिरबोधने तदुत्तरसूत्रं सनि च एवञ्च अबोधने अर्धे इनः गमादेशः गमादेशे प्रतिजिगमिषति बोधने प्रतिशिषति इति। इदानीं प्रत्ययिशन् तत्कथमिति चिन्तनीयम्। पूर्वदेव प्रक्रिया परन्तु लङ् प्रथमपुरुष बहुवचनं बहुवचने शेपि झस्य झोऽन्तः अन्तादेशः कृतः एवं अजादि धातुः भवति अतः आडागमः अनन्तरम् आटश्च वृद्धिः कथं वर्तते प्रत्ययिशिष आ नाम शप् प्रत्ययः अन् झोऽन्तः अन्तादेशः प्रत्ययिशिष आ अन् प्रत्ययिशिष आ अनयोः अतो गुणे पररूपम् प्रत्ययिशिष अन् पुनः अतो गुणे पररूपम् वारद्वयम् अतो गुणे पररूपे कृते प्रत्ययिशन् इति रूपम्। अत्र झोऽन्तः इति सूत्रेण अन्तादेशः कृतः। तत्र झि इति समुदायस्य अन्ति इति आदेशः झकारस्य अन्तादेशः इति न झि इत्यस्य अन्ति आदेशः नाम समुदायस्य समुदायः आदेशः इति पक्षे अल्विधित्वं नास्ति। यदि अल्विधित्वं नास्ति तर्हि स्थानिवदादेशो नल्विधौ इति सूत्रेण निषेधः न प्रवर्तते। तर्हि अनल्विधौ इति निषेधः नास्ति प्रत्ययिशिष अन् झित्वमस्ति तदानीं सिजभ्यस्त विधिभ्यश्च तेन सूत्रेण जुस् प्राप्नोति। अयं दोषः। इदानीं पंचमी समासः आश्रितः कथं वर्तते पूर्वस्मात् परस्य कार्ये कर्तव्ये स्थानिवद्भावः पूर्वस्मात् परस्य झेः जुसि कर्तव्ये पररूपस्य स्थानिवत्वम् यदि स्थानिवत्वं तदानीं शपा व्यवधानात् जुसापत्तिः नास्ति। सिजभ्यस्त विधिभ्यश्च सिचः अभ्यस्तात् विदेश्च परस्य परत्वं नास्ति तर्हि जुसापत्तिरूपदोषः वारितः।
पूर्वस्य विधौ इत्युक्तौ पूर्वस्य कार्यं किमपि नास्ति। अतः अत्र पंचमी समासाश्रयणस्य फलं किं भवति? प्रत्ययिशन्। अत्र जुस्वारणं फलम्। पंचमी समासः आश्रितः, तत्र प्रमाणं किम् इति ज्ञातव्यं किल। किं प्रमाणम् इत्युक्तौ पंचमी समासस्य आश्रयणादेव उभेभ्यस्तम् इति किल। उभे अभ्यस्तम्। उभे ग्रहणं किमर्थं? यत्र उभे श्रूयेते तत्रैव अभ्यस्त संज्ञार्थम्। नाम उभयोरपि श्रवणं यत्र वर्तते तत्रैव अभ्यस्त संज्ञा द्वित्वं कृतम्। तयोः उभयोरपि श्रवणं तदानीमेव। एकम् उदाहरणम्, ऐर्त्सन् इत्यत्र अभ्यस्तलक्षणः जुस् मा भूत्। एतदर्थम् उभे यत्र श्रूयेते इत्युक्तम्। ऐर्त्सन् उभयोः तत्र दर्शनं नास्ति। कथं नास्ति? ऐर्त्सन् इति किल। कथम् अस्याः प्रक्रिया? अर्धितुमिच्छति। अर्धितुम् इच्छति। कः धातुः? ऋध् धातुः। सन् प्रत्ययः। सनीवन्तर्ध तेन सूत्रेण इडागमः विकल्पेन विधीयते। इट्पक्षे भवतु अन्यद्रूपम्। इडभावपक्षे ऋध् स एवं वर्तते। एवं स्थिते परत्वात् एवं प्रतिपद विधेः बलवत्वाच्च द्वित्वात् पूर्वम् एत्वम्। केन सूत्रेण? आप्ञाप्युरुधामीत्। तेन सूत्रेण ऋकारस्य एत्वं कृतम् द्वित्वात् पूर्वम्। एत्वे रपरत्वे धकारस्य चर्त्वं कृतम्। तदानीं स तकार सकार अकार समुदायः स शब्दस्य द्वित्वं कृतम्। द्वित्वे अत्र लोपोऽभ्यासस्य अभ्यासस्य लोपः। लोपे ईर्त्सति इति रूपम्। यदि शत्रुप्रत्ययः लटः तदानीं ईर्त्सन् पचन् ईर्त्सन् इति रूपम्। इदानीम् ऐत्सन् तत्कथं? लङ् सन्नन्तात् लङ्। झिप्रत्ययः शप् पररूपम् अन्तादेशः सर्वं सामान्यं भवति। पुनः पररूपं पूर्वमुक्तं वारद्वयं पररूपं। पररूपे आडागमे आटश्चेति वृद्धौ किं भवति? ऐर्त्सन् इति रूपम्। अत्र अभ्यस्तलक्षणः जुस्माभूत्। एतदर्थं किमुक्तं? यत्र उभे श्रूयेते तत्रैव अभ्यस्त संज्ञा। एतदर्थ संपादनाय उभे ग्रहणम्। प्रकृते पंचमी समासः पूर्वस्मात् परस्य। तर्हि सन अकार शबकारयोः एकादेशः पररूपं कृतम्। तस्य स्थानिवद्भावः कुतः? पूर्वस्मात् परस्य। पूर्वस्मात् परस्य सिजभ्यश्च विधिभ्यश्च इति सूत्रेण जुस् क्रियते। एवञ्च जुसि कर्तव्ये स्थानिवत्वेन शपाव्यवधानम्। तर्हि जुसः प्राप्तिः नास्ति। तदानीम् उभे ग्रहणं सहार्थम्। अर्थात् उभे यत्र श्रूयेते तत्रैव अभ्यस्त संज्ञा। एवञ्च प्रकृते ऐर्त्सन् इत्यत्र दोषः नास्ति। ऐत्सन् इत्यत्र जुसापत्तिरूपदोषः परिहृतः। ऐर्त्सन् इत्यत्र दोषः वारितः सत्यं। तत्र वारणेपि प्रत्ययिशिषन् उभेभ्यस्तम्। उभे यत्र श्रूयेते तेनैव वार्यते जुस्। तर्हि पंचमी समासस्य का वा आवश्यकता इति प्रश्नः जायते। यदि पंचमी समासः नाश्रीयते तर्हि प्रत्ययिशिषन् तत्र दोषः प्रसज्येत।
कः दोषः झेः जुस् प्रसज्येत उपपादनं पूर्वं कृतं तद्रीत्या जुस् प्रसज्येत तद्दोषवारणाय पंचमी समासः अवश्यम् अंगीकर्तव्यः प्रकृते कुत्र योष्णः तत्र अनः अकारस्य लोपः कृतः पूर्वस्मात् परस्य नत्वे कर्तव्ये यदि स्थानिवत्वं तर्हि रसाभ्यां नोनस्मानपदे इति सूत्रेण नत्वं मास्तु तर्हि नत्वं योष्णः इति कथम् इत्युक्तौ अट्कुप्वाङ्नुं यवायेपि अटाव्यवधानेपि णत्वं सिद्ध्यति अतः योष्णः पूर्वस्मादपि विधौ स्थानिवद्भावः इति पक्षे तु एवं रीत्या मूले तु शब्दः प्रयुक्तः तु शब्देन अस्वारस्यं सूच्यते किं तत् अस्वारस्यं पंचमी समासस्य अनित्यत्वम् इति अस्वारस्यं प्रविगणय्य इति भाष्ये उदाहरणं दत्तं वर्तते एतत् पंचमी समासस्य अनित्यत्वे मानं पूर्वमुक्तं तु शब्दः प्रयुक्तः तु शब्द प्रयोगेण अस्वारस्यं किं तत् अस्वारस्यं पंचमी समासस्य अनित्यत्वं पंचमी समासस्य अनित्यत्वे प्रविगणय्य इत्युदाहरणमपि प्रमाणं कथं प्रविगणय्य प्र वि उपसर्गद्वयं तत्पूर्वात् गणयतेः चुरादि निच् अतएव गणयतेः क्त्वा प्रत्ययः क्त्वा प्रत्ययस्य ल्यबादेशः कुतः तत्र समासः कृतः समासे अनैपूर्वोक्त्वो ल्यप समासानन्तरं तत्र किं भवति ल्यबादेशः भवति गण तदनन्तरम् अतो लोपः आर्धधातुकोपदेशकाले यदकारान्तं तस्य अकारस्य लोपः लोपे ल्यपि लघुपूर्वात् अनेन सूत्रेण णेः अयादेशः प्रविगणय्य इति रूपं यदि पंचमी समासस्य नित्यत्वं स्यात् तर्हि पूर्वस्मात् परस्य नाम णेः अयादेशे कर्तव्ये अल्लोपस्य स्थानिवत्वं तर्हि अकारेण व्यवधानात् लघुपूर्वत्वं नास्ति लघुपूर्वात् नकारात् णेः परत्वाभावेन अयादेशः न भवेत् केन सूत्रेण यपि लघुपूर्वात् तेन सूत्रेण अयादेशः न भवेत् अतः पंचमी समासस्य अनित्यत्वं पंचमी समासस्य अनित्यत्व स्वीकारेण हे गौः अत्र वृद्धेः स्थानिवत्वात् संबुद्धि लोपापत्तिः नास्ति तदेव विव्रियते कथं हे गो गो शब्दः संबोधन प्रथमा विभक्तौ एकवचनं सुप्रत्ययः हे गो सु गोतो नित् णद्वद्भावः यदा नित् प्रत्ययः परत्वेन वर्तते तदानीम् अजो इणिति अजन्तस्याङ्गस्य वृद्धिः स्यात् इति निति च प्रत्यये परे अत्र वृद्धेः स्थानिवत्वं प्रकृते वृद्धेः स्थानिवत्वं यदि स्यात् तर्हि येङ्घ्रस्वात् संबुद्धेः संबुद्धिलोपः प्रसज्येत वृद्धेः स्थानिवत्वं नास्ति कुतः नास्ति पंचमी समासस्य अनित्यत्वात् स्थानिवत्वाभावादेव येङ्गन्तत्वाभावात् संबुद्धिलोपापत्तिः नास्ति कैयटः अन्यथा अभिप्रेति पंचमी समासः भवतु पूर्वस्मात् परस्य तर्हि हे गौः तत्र संबुद्धिलोपः प्रसज्येत तद्दोष वारणं कथम् इति प्रश्नः भवति तस्य समाधानमुच्यते कैयटेन
పూర్వస్మాత్ నిమిత్తత్వేన ఆశ్రితాత్ ఇది వ్యాఖ్యానం కరోతి. పూర్వస్మాత్ నిమిత్తత్వేన ఆశ్రితాత్ ఇది. పూర్వస్మాత్ నిమిత్తత్వేన, నిమిత్తం ఓకారః, తస్మాత్ పూర్వః గకారః, తతః పరః న భవతి. అతః సంబుద్ధిలోపః న తస్మాత్ విధిః. నామ పూర్వస్మాత్ నిమిత్తాత్ పరః విధిః న భవతి. పూర్వస్మాత్ నిమిత్తత్వేన ఆశ్రితాత్ ఇత్యర్థః. అత్ర నిమిత్తం కః భవతి? ఓకారः. తస్మాత్ పూర్వः గకారः. తస్మాత్ విధిః న భవతి. అతః సంబుద్ధిలోపః న తస్మాత్ విధిరితి స్థానివత్వస్య ప్రసక్తిః నాస్తి ఇతి ఏవం రీత్యా కయ్యటః అభిప్రేతి. వస్తుతః తథా వ్యాఖ్యానే నిర్భరः నామ ప్రామాణ్యం కిమపి నాస్తి ఇతి శేఖరకారः అభిప్రేతి. అత్ర సిద్ధాంతः ఉచ్యతే శేఖరకారస్య అభిప్రాయः. పంచమీ సమాసస్య అనిత్యత్వే ప్రమాణం నాస్తి ఇతి. పూర్వస్మాత్ అవ్యవహిత పరస్యైవ కార్యే కర్తవ్యే స్థానివత్వం స్థానివద్భావः. ప్రకృతే పూర్వస్మాద్ అవ్యవహిత పరస్య కార్యం న క్రియతే ఓకారేణ వ్యవధానాత్. అతః స్థానివత్వాభావేన అత్ర ఏంగంతాత్ పరత్వాభావాత్ సంబుద్ధిలోపస్య ప్రసక్తిః నాస్తి. పంచమీ సమాసస్య యది నిత్యత్వం తర్हि ప్రవిగణయ్య ఇతి కథం భవతి ఇతి ప్రశ్నః. తస్య సమాధానముచ్యతే ప్రవిగణయ్య తత్ర స్థానివద్భావలబ్ధ అకారస్యైవ వ్యపదేశివద్భావేన లఘుపూర్వత్వం. ఏవంచ స్థానివత్వ సత్వేపి ప్రవిగణయ్య ఇత్యత్ర దోషః నాస్తి. ఏవంచ పంచమీ సమాసస్య అనిత్యత్వే ప్రమాణం నాస్తి ఇతి శేఖరకారస్య అభిప్రాయः. పూర్వత్రా సిద్ధే న స్థానివత్. పూర్వత్రా సిద్ధీయే కార్యే కర్తవ్యే స్థానివత్వస్య ప్రసక్తిః నాస్తి. అచః పరస్మిన్ పూర్వవిధౌ ఇది ఏతద్దృష్ట్యా త్రిపాద్యాః అసిద్ధత్వం. సపాద సప్తాధ్యాయాం వర్తతే. ఏతద్దృష్ట్యా త్రిపాద్యాః అసిద్ధత్వం తర్हि తత్ర అతిదేశస్య ప్రసక్తిః నాస్తి. అతః న్యాయసిద్ధానువాదः అయం. పూర్వత్రా సిద్ధే న స్థానివత్ ఇతి. త్రిపాద్యాం వతిఘటితాని యాని అతిదేశాంతరాణి వర్తంతే తేషాం త్రిపాద్యాం ప్రవృత్తిః భవతి. స్థానివత్ స్థానివదాదేశో నల్విధౌ. ఏవంచ స్థానివత్ ఇత్యాదీనాం త్రిపాద్యాం ప్రవృత్తిః భవతి. అసిద్ధ బహిరంగమంతరంగే వతిఘటితం న భవతి. అతః అంతరంగ పరిభాషాయాః త్రిపాద్యాం ప్రవృత్తిః నాస్తి. అంతాదివచ్చ వతిఘటితం భవతి త్రిపాద్యాం ప్రవృత్తిః. ఏవంచ వతిఘటితానాం త్రిపాద్యాం ప్రవృత్తి స్వీకారాదేవ అమి క్షీరపేణ ఇత్యాదౌ అమి మేత్వం మత్వం ఏత్వం సిద్ధ్యతి. క్షీరపేణ అణత్వం సిద్ధ్యతి. కథం సిద్ధ్యతి? అమి ఏకం రూపం పశ్యామः. అమి కథం ఇత్యుక్తౌ అధశబ్దः అసౌ అము అమి జస్ ప్రత్యయः చ్యదాజ్యత్వం పరరూపం జసః షీ ఆదేశः అద ఈ గుణే అదే ఏకారస్య అధః సంబంధిత్వం. క్షీరపేణ పే న పే ఇత్యస్య ఉత్తరపదత్వం పూర్వాంతవద్భావేన. ఏవంచ అంతాదివచ్చ
त्रिपाद्यां प्रवृत्ति स्वीकारात् पूर्वान्तवद्भावेन आदौ अधः संबन्धित्वम् उत्तरपदत्वम् अन्यत्र उभयं लब्धम्। एवञ्च अमी एतयीद् बहुवचने क्षीरपेण तत्रापि अणत्वं सिद्धम् उभयत्रापि। एवञ्च पूर्वत्रा सिद्धेन स्थानिवत् इति किल तस्य अपवादः वर्तते। तस्य दोषः संयोगादिलोप लत्वणत्वेषु संयोगादिलोपे कर्तव्ये लत्वे कर्तव्ये एवमेव अणत्वे कर्तव्ये पूर्वत्रा सिद्धेन स्थानिवत् इत्यस्य प्रसक्तिः नास्ति। प्राचीनाः किं वदन्ति नमुने इति सूत्रं वर्तते न इति योग विभाग सिद्धार्थानुवादकम् इदं वचनं। किं वचनं तस्य दोषः संयोगादिलोप लत्वणत्वेषु इति। परन्तु प्राचीनैः यदुक्तं नमुने इति योग विभाग बलाति इत्युक्तं तत्तु न युक्तं। पद्दन्नोमास् षष् प्रभृतिषु इति वर्तते। तत्र प्रभृतिग्रहणं प्रकारार्थम् इत्युक्तं। प्रकारः नाम सादृश्यं तच्च सुप्त्वेन सादृश्यम्। एवञ्च षष् प्रभृतिषु सुप्त्वेन न केवलं शशादिषु सुट्यपि एते आदेशाः प्रवर्तन्ते। कुत्र मांसस्य पचनी मांस पचनी प्रत्ययलोपे प्रत्ययलक्षणम् अत्र मांस मांस सुप्त्वेन सादृश्यात् अत्र पद्दन्नोमास् आदेशः सिद्ध्यति। केचित् किं वदन्ति शब्दत्वेन सादृश्यम् इति वदन्ति तन्न युक्तं। कुतः वा शोकस्यै रोगेषु शोकादिषु परेषु हृदय शब्दस्य हृदादेशः विधीयते। हृदय शब्दस्य कः आदेशः विधीयते हृत् आदेशः। हृदय शोकः हृच्छोकः रूपद्वयम्। अत्र शब्दत्वेन यदि सादृश्यं तर्हि पद्दन्नोमास् तेनैव सिद्ध्यति। तर्हि वा शोक इति वार्तिकं व्यर्थं स्यात्। नस् नासिकाया यत्तस् क्षुद्रेषु इति वार्तिकम्। नासिकायै हितं नस्यम् इति नासिका शब्दस्य नस् आदेशः। नासिकया क्षुद्रः नस् आदेशः न क्षुद्रः नस् आदेशः। अत्रापि यदि शब्दत्वेन सादृश्यं पद्दन्नोमास् तेनैव सिद्ध्यति तर्हि वार्तिकं व्यर्थं स्यात्। सुप्रभृतिषु इत्येव भवतु षष् प्रभृतिषु इति किमर्थमुक्तम् इति पुनः तत्र प्रश्नः जायते। षष् प्रभृतिषु इति कथनेन शशादिभिन्ने सुटि सुटि नाम स्वादि पञ्चवचनानि तत्र पदाद्यादेशानां क्वाचित्कत्वं लभ्यते। अतएव पद हृद निश् तेषां ग्रहणं कुत्र पद्दन्नोमास् इति सूत्रे एतेषां त्रयाणां ग्रहणं चरितार्थम्। कुतः एते त्रयः नाम पाद पद इत्यादि रीत्या द्विविधाः शब्दाः कोशे पठिताः। पादशब्दोऽपि वर्तते पद अपि वर्तते कुत्र कोशे। तर्हि पादशब्दस्य पुनः पदादेशस्य का वा आवश्यकता। प्रयोजनं किम् इत्युक्तौ षष्प्रभृतिषु इत्युक्तत्वेन क्वाचित्कत्वम्। एतेषाम् अर्थात् अत्रैव प्रयोगः अत्र न प्रयोगः इति नियमः तत्र कर्तुं न शक्यते।
लक्ष्यानुरोधेन तेषां तत्तत् प्रयोगाः इति तत्र लभ्यते नाम क्वाचित्कत्वं तत्र उपलभ्यते एतेषां नाम पद हृद एतेषां त्रयाणां कोशे पाठात् त्रयः कोशे पठिताः अतएव तद्विषये सु औजस् अम् औट् एतत् प्रत्यय विषये प्रयोगस्य क्वाचित्कत्वं तदर्थं किमुक्तं शश् प्रभृतिषु इति सुप्रत्यय मात्रे यदि प्रवृत्तिः तर्हि क्वाचित्कत्वं तत्र क्वाचित्कत्व रूप व्यवस्था तत्र न संभवति अतः तेषां ग्रहणं व्यर्थं स्यात् सुप्रभृतिषु इत्युक्तौ सुटि क्वाचित्कत्व बोधनं न संभवति तर्हि पदादीनां पादादीनां कोशसिद्धतया सूत्रे पुनः तेषां ग्रहणं व्यर्थं स्यात् अतः क्वाचित्कत्व बोधनाय किमुक्तं शश् प्रभृतिषु नाम सुटि क्वाचित्कत्वम् एतेषाम् आदेशानां क्वाचित्कत्वं बोध्यते प्रकारार्थत्वे अत्र भाष्यं प्रमाणं शश् प्रभृतिषु इत्युच्यते अशश् प्रभृतिष्वपि दृश्यते शलादोषणी ककुद्दोषणी इति भाष्यं तेन किं लभ्यते तत्र प्रभृतिग्रहणं प्रकारार्थम् इति लभ्यते वस्तुतस्तु पदादयः आदेशाः न पदादीनि प्रकृत्यन्तराणि इति सिद्धान्तपक्षः पदादीनां यदि आदेशत्वं तर्हि कोशे उभयोः पाठः न भवति प्रकृत्यन्तरत्वेन पदादीनाम् अनादेशत्वात् उभयोः पाठः संगच्छते अत्र प्रश्नः भवति कोशे पठिताः पदादयः लोकप्रसिद्धार्थ शब्दानुकरणत्वेन अभिव्यक्त पदार्था ये स्वतंत्र लोकविश्रुताः शास्त्रार्थः तेषु कर्तव्यः इति प्रसिद्धार्थकत्वस्यैव ग्रहणं तेन न्यायेन अनुकरणस्य ग्रहणं नास्ति लोकप्रसिद्धार्थ शब्दानुकरणत्वम् एतेषां कोशे पठितानां शब्दानां एवञ्च तेषां पदाद्यादेशत्वं न संभवति तर्हि प्रभृतिग्रहणस्य प्रकारार्थत्वे स्वान्तं हृन्मानसं मनः इत्यादेः प्रयोजनत्वं प्रदर्शितं भाष्ये प्रयोजन प्रदर्शनम् असंगतं भवति किल इति शंका कृता किं कथं शंका कृता स्वान्तं प्रभृतिग्रहणं प्रकारार्थम् इत्युक्तं प्रभृतिग्रहणस्य यदि प्रकारार्थत्वं तर्हि स्वान्तं हृन्मानसं मनः इत्यादेः प्रयोजनत्व प्रदर्शनम् असंगतं स्यात् इति चेत् उच्यते कोशे ये शब्दाः पठिताः ते सर्वेपि अर्धविशिष्ट शब्दपराः तेषाम् अनुकरणत्वे प्रमाणं नास्ति अत्र आक्षेपः क्रियते पर्यायपदघटित स्थले कथम् आक्षेपः क्रियते विष्णुर्नारायणः पर्यायपदघटित स्थलं कोशादौ एतेषां पाठः वर्तते तत्र विरूपाणामपि समानार्थानाम् इति किल वार्तिकं विरूपाणामपि समानार्थानां तत्र एकशेषः कुतः न भवति इति प्रश्नः समाधानमुच्यते यदि एकशेषः भवति तर्हि विष्णुः अथवा नारायणः एकस्यैव शब्दस्य शेषः स्यात् तत्तत् शब्दस्वरूपस्य सम्यक् बोधः न स्यात्
अयं तत्र संशयः भवेत्। अत एव सूत्रस्य प्रामाण्यमपि वर्तते। किं प्रामाण्यं? यत्तदेतेभ्यः परिमाणेवत्। अत्र सूत्रे यत्तदेतेभ्यः एकशेषः न कृतः। कोशे शब्दानां शब्दपरत्वम्, अत एव एकशेषः न भवति। कोशे पूर्वं शक्तिग्रहाभावात् अर्धपरत्वं न संभवति। केवलं एते शब्दाः एकार्थाः इति सामान्यतः बोधः जायते। विशेषरूपेण तत्र शक्तिग्रहः नैव जायते। संख्याविषाय पूर्वस्य अन्नस्य अहन् अन्यतरस्यां ङौ इति सूत्रम्। संख्याविषाय पूर्वस्य अन्नस्य अहन् अन्यतरस्यां ङौ। अत्र संख्याविषायेभ्यः इति वक्तव्ये किमुक्तं? संख्याविषाय पूर्वस्य। अनेन सूत्रेण किमुक्तं? संख्याविषाय पूर्वस्य अन्नस्य अहन् आदेशः विकल्पेन विधीयते। पूर्वशब्दः किमर्थं? संख्याविषायेभ्यः इति पञ्चम्यन्तं भवतु इत्युक्तौ पूर्वपदग्रहण सामर्थ्यात् उत्तरपदे इत्यस्य षष्ठ्यन्तत्वेन परिणामः। एवञ्च उत्तरपदस्य अह्न शब्दस्य अहन् आदेशः। नो चेत् उत्तरपदे परे इत्यर्थः स्यात्। उत्तरपदे परे अह्न शब्दस्य अहन् इत्यादेशः इत्यर्थः स्यात्। तथा सति द्व्यह्न प्रियः इत्यत्रैव स्यात्। द्व्यह्नः इत्यत्र न भवेत्। द्वयोः अह्नोः भवः तद्धितार्थोत्तरपदसमाहार्य च इति सूत्रेण समासः। कालात् ठञ् ठञ् प्रत्ययः। द्विगोः लुगनपत्ये तेन सूत्रेण तद्धितस्य लुक्। राजाः सखिभ्यश्टच् टच् प्रत्यये तत्र अन्नोन्नयेतेभ्यः अन्नादेशः द्व्यह्नः। विभाषानिश्योः विकल्पेन तत्र अल्लोपे विकल्पेन अल्लोपे किं भवति? द्व्यह्नि द्व्यहनि आदेशपक्षे। अन्नादेश अभावपक्षे द्व्यह्ने नाम अन्नशब्दस्य अहन् तत्र अल्लोपः विकल्पेन तदानीं लोपद्वयम्। अन्नादेश अभावपक्षे अन्नादेशस्य अहन् आदेश अभावपक्षे द्व्यह्ना ये द्व्यह्ने। इदानीं द्वे अहनि प्रिये यस्य सः द्व्यह्न प्रियः। अत्र प्रियशब्दः उत्तरपदम्। तस्मिन् परे एव अहन् तत्रैव स्यात्। अतः किं वक्तव्यम्? उत्तरपदे इति यत् सप्तम्यन्तं वर्तते तत् षष्ठ्यन्तम्। उत्तरपदस्य अह्न शब्दस्य अहन् आदेशः न तु उत्तरपदे परे इत्यर्थः।